श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 82। प्रद्युम्नो रौक्मिणेयः स खलु तव कला शम्बरेणाहृतस्तं हत्वा रत्या सहाप्तो निजपुरमहरत् रुक्मिकन्यां च धन्यां तत्पुत्रोऽतानिरुद्धो गुणनिधिरवहद्रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना रुक्म्यपि द्यूतवैरात् बाणस्य सा बलिसुतस्य सहस्रबाहोर्माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत् योगिन्यतीव कुशला खलु चित्रलेखा तस्याः सखी विलिखति तरुणानशेषान् तत्रानिरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुखमारमन्तं चैनं कथञ्चन बबन्धुषि सर्वबन्धौ श्रीनारदोक्ततदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः पुरीपालः शैलप्रिय दुहितृनातोऽस्य भगवान् समं भूतव्रातैः यदुबलमशङ्कं निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहः प्रद्युम्नेन त्वमपि पुरहन्त्रा जगटिषे निरुद्धाशेषास्त्रे मुमुहुषि तवास्त्रेण गिरिशे धृता भूता भीताः प्रमथकुलवीराः प्रमथिताः परास्कन्दत्स्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिभिदे चापाणां पञ्चशत्या प्रसभमुपगते छिन्नचापेऽथ बाणे व्यर्थे याते समेतो ज्वरपतिरशनैरज्वरी त्वज्वरेण ज्ञानी स्तुत्वाथ दत्त्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तर्ज्ञानवन्तः अपि च बहुतमसा रौद्रचेष्टा हि रौद्राः बाणं नानायुधोग्रं पुनरभिपतितं दर्पदोषाद्वितन्मन् निर्लूणाशेषदोषं सपदि बुभुदुषा शङ्करेणोपगीतः तद्वाचाशिष्टबाहू द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगमः सानिरुद्धः सहोषः मुहुस्तावच्छक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाणे निलसखं विधिं वत्सस्ते ये गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते द्विजरुषा कृकलासवपुर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। श्रीकृष्णाय परब्रह्मणे नमः।